सर्वनाटक न भवामि मम धनं परिशोधय भ्रातः अहं तव हस्तो पादोच्चारितानि न प्रविशामि। कोऽस्ति? सहना आगतः आनेतम् अल्पधनम् अवाभ्यं रक्षितं तत्तस्मै दद्यां येन केनचित् उपायेन मुक्तौ भवेम। केवलं 3 रूप्यकाणि सन्ति, एतानि कस्मै दास्यसि? चेतं कथं कम्बलम् आनेष्यसि? पौषमाघरात्र्यां कथं प्रविशसि? तं कथयम् उत्पादित सस्य संग्रहे दास्यसि, किन्तु अधुना तु न। कीदृशम् अस्मादृशां कृषकाणां जीवनं, कदाचित् अनावृष्टिः, कदाचित् जलव्यापनं, कदाचित् शीते स्वस्य क्षेत्ररक्षणं। पौषमासेषु क्षेत्रं गच्छन्नपि भयमनुभवामः, कदाचित् शीतकाले शरीरहानिः, कदाचित् अरण्यपशूनां भोजनं वा इति को जानाति। परेषां जठराग्नेः प्रशमितुं स्वगृहस्य प्रदीपः निर्वापनीयः, आत्मोदरस्य सुधा सहनीया भवति। मुन्ने शृणु। किमर्थम्? अयं सहना खलपुरुषः, स न अनुमोदयिष्यसि, अपभाषणं करिष्यसि, शिशिरे वयं म्रियमाणा चेत्, किन्तु एतस्य समस्यायाः समाधानं कर्तव्यम्। आनय रूप्यकाणि देहि, कम्बलविषये अन्यत् किमपि समाधानं चिन्तयामि। अन्यथं किं समाधानं करिष्यसि? कश्चित् कमलं दानं करिष्यसि वा? न जानामि कियतं ऋणं सृष्टं वा समाप्तमेव न भवति। शृणु, किमर्थं कृषिकार्यं न परित्यज्यसि? यदि परिश्रमेण कृषिकृते अपि सस्यं सृष्टुं न भवति तर्हि किं कर्तव्यं? ऋण परिशोधनार्थमेव अस्माकं जीवनं। कृषि परित्यज्य दैनिक शुल्क दासत् कृत्वा अहं रूप्यकाणि न दास्यामि, न दास्यामि। अतः मया किम् अपशब्दं श्रोतव्यः? किमर्थम् अपशब्दं कथिष्यति? सः अस्माकं स्वामिव। त्वं रूप्यकाणि देहि। अधुना कृषि परित्यज्य नृत्यकारेण अपि एका रोटिका सुखेन खादेतु शक्नुमः। उत्तम कृषिकार्यम्। परिश्रमेण धनं रक्षित्वा कम्बलं क्रयार्थं 3 रूप्यकाणि सङ्गृहीतवन्तः। अद्य तानि अपि अवृता भविष्यन्ति। भगवान्, कृषकाणां किं गति? परेषा दुष्टो वयम् अन्नदातारं, परस्माकं किमपि नास्ति। न देहेन, न मनसा, न धनेन। अनावृष्टि, अतिवृष्टि, साहुकाराणां बन्धनेषु सततं निबद्धाः वयम्। भगवान्, कदापि अस्मान् कार्यस्य जीवनं न वा। पौषमासस्य एषा कृष्णरात्रिः प्रतीयते, यदाकाशं तारका अपि शीतप्रकोपेण कम्पन्ते। जभरा त्वं सुखेन स्वपति वा? एतस्मिन् शीते अवां निद्रा न प्राप्नुमः, शीतम् अनुभवसि। मया उक्तम् आसीत् यत् गृहे अङ्गारसमीपं शयनं कुरु। किमर्थम् आगतवान्? अहं किं करोमि? अन्ये अनेके भगवन्तः स्थूलकम्बलैः उपविष्टाः सन्ति, तेषां समीपं गन्तुं भीतो भवसि। वयं परिश्रमं कुर्मः, ते आनन्दं लभन्ते। प्राप्स्यसि चीलं वस्य चैत्रं नापगच्छ, क्षणं मनः परिवर्तते एव। अद्य अधिकं शैत्यम् अनुभूतः, स्वहम् अत्र शुष्कगुल्मान् विस्तारयामि, तत्रैव प्रविश्य स्थास्यसि, तदा शैत्यं नापगच्छति। यत् किमपि भवतु नाम, अधुना अहं निद्रां करिष्यामि। हे भगवान्, एतत् शैत्यं कश्चित् पिशाचवत् मम वक्ष आदप्नोति। अरे जबरे, त्वम् अत्र आगच्छ। शुनः शरीरात् न जाने कीदृशी दुर्गन्धि निसरति स्म, परन्तु सः तम् अङ्के निधाय एवं सुखम् अनुभवति।
यत् अत्र मासेषु अपि न प्राप्तम् आसीत्। संभवतः जबरा एव अजानात् यत् स्वर्गः अत्र। हल्कु पवित्र आत्मनि तं शुणं प्रति घृणाया गन्धः अपि न आसीत्। स्वस्य कञ्चित् अभिनं मित्रं भ्रातरं वस यत्या तत्पर्या लिङ्गे। सा हल्कु स्वव्या दीन्या आहता नैव आसीत्। यया सह एतादृशदशायां निषिद्धः। एतादृशी अपूर्वा मैत्री तथा तस्य आत्मनि सर्वद्वारणेन उन्मुक्ता कृता आसीत्। अपि च तयोः एकः अणुप्रकाशेन प्रदीप्तः आसीत्। सद्य कश्चित् पशु शब्दध्वनिः जबराया श्रुतः। अनया विशेष आत्मीयतया तस्मिन् एका नवा स्फूर्तिः समुत्पन्ना आसीत्। सः हल्कु कृते क्रमं चुचुकाणेन तम् आह्वयत्, परन्तु सः तस्य समीपं नागच्छत्। क्षेत्रं पठितः धावन् सः श्वारवा कृतः आसीत्। क्षणं यावत् समीपम् आगच्छति चेत् पश्चात् शीघ्रं धावति च। तम्निषु रक्तस्थाने हेम प्रवहेति। सः हल्कु अवनमितं भूत्वा आकाशं प्रति अपश्यत्। अधुना कियती रात्रिः अवशिष्टा इति। शिशिर ऋतुकारणात् पत्राणि वृक्षेव पपन्ति स्म। गच्छेयं पत्राणि एकत्रितानि कुर्यान् तानि ज्वालेन शैत्यमपगेयम्। रात्रां यदि कश्चित् पत्रसङ्गृहीतवन्तः मां पश्यत् स भूतिति अवश्यं चिन्तयेत्। कः वा जानाति कश्चित् पशु निर्णयः उपविष्टः स्यात्, परन्तु शैत्यतापात् अधुना नैव शय्यते। जबरा अधुना नैव शय्यते शैत्यम्। आगच्छ वाटिकायां पत्राणि सङ्गृह्य अग्निं संतापयेताम्। यदा स्वस्थौ शतां तदा आगत्य शान्तं सहिष्यामहे। अधुना बह्वी रात्रि अवशिष्टा सन्ति। कीदृशी उत्तमा सुगन्धी आगच्छति। जबरे तव नासिकात् अपि सुगन्धी आगच्छति। नग्नपातौ परिम्लायितौ भवतः गूढाग्निः संगृहीतः। अधुना अस्मिन् शैत्यं ज्वालेन भस्मात् करोमि। क्षणाभ्यन्तरे कुडाग्निः प्रज्वलति आसीत्। तस्य ज्वाला उपरि स्थानां वृक्षाणां पत्राणि संस्पृश्य पलायन्ते स्म। तेन स्थिरप्रकाशेन वाटिकास्थ विशाल वृक्ष एवं प्रतीयन्ते स्म। अंधकारस्य तस्मिन् अनन्तसागरे एषः प्रकाशः एकानव इव कम्पितः। हल्कु अग्नितापम् असेवत्। शीतस्य असीम शक्तो विजेता सः वा विजयगर्वं हृदये स्थापयितुम् असमर्थः आसीत्। किं भो जबरे अधुना नानुभूते शैत्यम्। यत्किं शैत्यम् अधुना विपश्यति। प्रथमं तावत् उपायः अयमेव आभ्यां चिन्तितः, अन्यथा कथं वा एतादृशेन पीडितौ शताम्। अस्तु आगच्छ, एवं कूडाग्निः संलभ्य एतस्य पारं यस्यामः। पश्यामः का पारं निर्गच्छति। यदि त्वम् अग्निः ज्वलितः स्यात् नाहं तदर्थम् औषधं करिष्ये। चलतु क्रीडामः। चलो एकं द्वे त्रीणि। चलतु उत्तिष्ठतु। एकं द्वे त्रीणि। उत्तमं। चलतु एकं द्वे त्रीणि। एकं द्वे त्रीणि। एकं द्वे त्रीणि। एकं द्वे त्रीणि। एतत् समीचीनं नास्ति। उपरि भागतः कूर्दन आगच्छ। पत्राणि ज्वालितानि आसन्। वाटिकासु पुनः अन्धकारः आच्छन् आसीत्। पत्रभस्मिषु कुत्रचित् क्वचित् मन्दाग्निः अवशिष्टः आसीत्। सः वाक्प्रवाहेन समुत्थितः जायते स्म। क्षणान्तरे पुनः नेत्रे अनिमील्यते। हल्कु पुनः परिस्तरणम् ओढनोत्। तप्त पत्रभस्म समीपे उपविश्य एकं गीतं मन्दम् अगायत्। तस्य शरीरे तप्ताभाः आगता आसीत्, परन्तु यथा शैत्यं वर्धितम् आसीत् आलस्यं तथा विभवति स्म। जबराया स्वावरेण शक्तरेण सह क्षेत्रं प्रति अधावत्। हल्कु एवम् अनुभवत् यत् पशूनां एकः सङ्घः क्षेत्रं प्रति अधावत्। सम्भवतः गव्यानां सङ्घः स्यात्। तासां चळवन् धावन् शब्दः स्पष्टतो कणो आगच्छन्ति स्म। तेषां चर्चर भूत्वा भक्षण शब्दो श्रूयन्ते स्म। नहीं, जबरायां स्थितौ कश्चित् पशु स्वच्छक्षेत्रं नैव आगमिष्यति। सः अवश्यं दन्तैः कर्दयेत्। अहं भ्रमपीडितः अस्मि। मया किमपि न श्रूयते। मामपि कीदृशी भ्रान्ति। जबरे लियो। जबराया श्वासशब्दम् अकरोत्। तस्य सविधे नैवागतः। सा आत्मनं पठन्तु पुनः नेत्रे निमील्यते। कथं स तापसौक् प्रविष्टः आसीत्।
अस्मिन् क्षेत्रे वातावरणं शस्यक्षेत्रगमनं पशूनां पश्चात् च धावन् अस्मे असह्यमाविभक्तिः अस्ति स स्वस्थान त्यागं नैव करोति। उत्तिष्ठ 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 त्वमत्र आगतार्मत तत्र सर्वाणि सस्यानि समाप्तानि। अहं साक्षात् मारणात् जीवितः जातः तुभ्यं सस्यचिन्ता उदरे एतादृशः शूलः समुत्पन्नः यं केवलम् अहं जाने। इदानीं दैनिक शुल्कदासः कृत्वा ऋणपरिशोधः करणीयः। रात्रौ शेते यत्र शयनमपि न भवेत्। अहम् अस्य सस्यक्षेत्रस्य व्ययं न दास्यामि, वसामि एव जीवनाय कृषिकृते न मृत्यवे। जबरा अधुना यावस्यते एतादृशं शयनं स कदापि पूर्वं नैव करोत्। अद्य गत्वा सेनावतु सस्यानि पशुभिः भक्षितानि, वयमेकमपि पदार्थं न परिशोधयिष्यामि। रात्रौ आश्चर्यजनकं शैत्यम् आसीत्। अहं किं वदामि, त्वं किं शृणोषि? त्वं भत्सनादायिनी वाक् वदसि, सहनाय एतेषु वचनेषु किं प्रयोजनं? तव सस्यक्षेत्राणि यत्पथवा खादन्तु, नो चेत् अग्निसंयोजितानि भवन्तु, तस्मै तु सकुशीलः ऋणपरिशोधय एव अपेक्षते। तत् कृषि त्यज्यतुम् अहं तादृश कृषि त्यक्तवान्। ममापि मनः एव वदसि कृषिकार्यं तरेयं पुण्ये तदर्थं सत्यं वदामि, परन्तु दैनिक शुल्कदासत्वस्य स्मरणे मनः उद्वेलितः भवति। कृषकस्य सन्तानः सन् अधुना दैनिक शुल्कदासत्वं नैव करिष्येत्। भवतु नाम सुमति दुर्गति कृषिकर्मणः मर्यादा नैव नाशयिष्यामि। जबरे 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 जबरा मृता जबरा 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 जबरा